जय जिनेंद्र ऋषिमंडळ हा मंत्र अत्यंत ऊर्जावान शक्तिशाली महामंगलकारी मंत्र आहे हा ऋषिमंडळ मंत्र स्मरण करण्याने ऐकण्याने संपूर्ण ब्रह्मांडाची सकारात्मक ऊर्जा आपल्या आसपास एकत्रित येते आपण सकाळी ब्रह्ममुहूर्तावर ह्या महामंत्राची कमीत कमी सत्तावीस वेळा जाप केला पाहिजे मङ्गलं भगवान् वीरो मङ्गलं गौतमोगनी गनी मङ्गलं कुन्दकुन्दाद्यो जैनधर्म दर्शनस्य आनचारित्रेभ्यो ह्रीं नमः ॐ रां ह्रीं ऋं ऋं रैं रैं प्रहा असि आौसा सम्यग्दर्शनस्य असि ओसा सम्यग्दर्शनज्ञान चारित्र्येभ्यो रीं नमः ॐ रां ्रीं ऋं ऋं रैं रैं रहा असि औसा सम्यग्दर्शनज्ञानचारित्र्येभ्यो रीं नमः रैं रैं रहासीसा सम्यग्दर्शनज्ञानचारित्रेभ्यो ह्रीं नमः ॐ रां ह्रीं ऋं ऋ रैं सि औषा चारित्रेभ्यो रीं नमः ॐ रां रीं ऋं ऋं रैं रैं रहा असि औसा सम्यग्दर्शनज्ञानी चारित्रेभ्यो ह्रीं नमः ॐ रां ह्रीं ऋं रूं रैं गैं रहा असि सम्यग्दर्शनज्ञाने चारित्रेभ्यो रीं सम्यग्दर्शनज्ञानं चारित्रेभ्यो रीं नमः ॐ रां प्रीं ऋं ऋं ह्रैं रैं रहा असी सा सम्यग्दर्शनज्ञानचारित्रेभ्यो ्रीं नमः ॐ रां ह्रीं रुं रुीं रैं रहा अस्य सम्यग्दर्शनज्ञाने चारित्रेभ्यो सम्यग्दर्शनज्ञानी चारित्र्येभ्यो ह्रीं नमः ॐ राम ह्रीं ऋं ऋं रैं रहासी आौ सा सम्यग्दर्शनज्ञानी चारित्रभ्यो रीं नमः ओ रां ्रीं ऋं ऋ रैं रैं रहा असि आओसा चारित्र्यभ्यो रीं नमः ओसा सम्यग्दर्शनज्ञान चारित्र्यभ्योरीं नमः दर्शन सम्यग्दर्शनज्ञान चारित्र्येभ्यो प्योरी असि औ सा सम्यग्दर्शनज्ञानचारित्र्येभ्यो री नमः ॐ राीं ऋं रीं रहा असि औ सा सम्यग्दर्शनज्ञानचारित्रेभ्यो री सम्यग्दर्शनज्ञानचारित्र्येभ्यो रीं नमः ॐ रां ह्रीं ऋं रैं रहा असि आौ सा सम्यग्दर्शनज्ञानी चारित्र्येभ्यो रीं नमः ॐ रां ह्रीं ऋं ऋं रैं रहा असि आौ सा सम्यग्दर्शनद्यानचारित्र्येभ्यो ह्रीं नमः ॐ रां ह्रीं ऋं ऋ रैं रैं रहा असी सा सम्यग्दर्शनज्ञानारित्र्येभ्यो री सम्यग्दर्शनज्ञानचारित्र्येभ्यो रीं नमः सम्यग्दर्शनज्ञानी चारित्रेभ्यो रीं नमः ॐ रां ह्रीं ऋं ऋं ह्रीं रैं रहा असि आौसा सम्यग्दर्शनज्ञानी चारित्रेभ्यो ह्रीं नमः ॐ ह्रीं रैं रहा असीसा सम्यग्दर्शनज्ञानचारित्र्येभ्यो ्रीं नमः ॐ रां ीं ऋं ऋं ह्रीं रैं रहा असी सा सम्यग्दर्शनज्ञानचारित्र्येभ्यो री